प्रजाभिरग्ने अमृतत्वमस्यास्मैत्वं सुकृते जातवेदकुलोकमन्ये तृणवस्योनम् अश्विनो सपुत्रिणं वीरवन्तं गोमन्तको रजिन्द्रशते स्वस्ति हे सुपुत्रशमस्वावृत्रं कामकादयः इन्द्रादिरिष्यते उक्षे सोम इन्द्रं ममादनीथे नीथे मघवादगुं सुदासः पितरन्नपुत्रा स्वमानरक्षा अवसेहवन्ते अग्नेरसेन तेजसा जातवेदो विरोचते अहो अङ्गजाविषगुं रसेन समसृक्ष्महि यस्माको अग्रहागमन्तं मासको सृजवच्चसा वसुमतिः कमस्यग्ने विभावसुः वामग्ने वसुपतिं वसूनामभिप्रमन्दे अध्वरेषु राजन् वाजं वाजयन्तो जये माभिष्यामवत्सुधीर्मर्त्याना वामग्ने वाजसातमं विप्रावर्धन्ति सुष्ठुताम् स्वसुवीर्यम् अयनो अग्निर्वरिवः कृणात् पजं मृधः पुर एतत्प्रभिन्दन् शत्रूञ्जयतु जलवृषाणोऽयं वाजञ्जयतु वाजसासौ अग्निनाग्निः समिध्यते अविग्रहपतिर्युवा यज्ञे अग्निना विप्रो विप्रेण सन् सदा समिध्यते लग्नेषु जयस्तमविज्योतिषा ब्रह्म
ब्रह्मा ब्रह्म वै ब्रह्म ब्रह्म वै देवानां देवानां वै ब्रह्म ब्रह्म वै देवानां देवानां वै देवानां बृहस्पतिर्देवानां वै देवानां बृहस्पतिः देवानां बृहस्पतिर्देवानां देवानां बृहस्पतिः ब्रह्मणा ब्रह्मणा बृहस्पतिर्देवानां देवानां बृहस्पतिर्ब्रह्मणा ब्रह्मणा ब्रह्मणा बृहस्पतिर्ब्रह्मणैवैव ब्रह्मणा बृहस्पतिर्ब्रह्मणैव ब्रह्मणा ब्रह्मणैवास्मास्मादेव ब्रह्मणा ब्रह्मणैवास्मै अस्मा एवैवास्मै यज्ञमस्मा एवैवास्मै अस्मै यज्ञं यज्ञमस्मास्मै यज्ञमवाप यज्ञमस्मास्मै यज्ञमवाप यज्ञं यज्ञमवरुन्धे रुन्धेव यज्ञं यज्ञमवरुन्धे रुन्धे रुन्धे वावरुन्धे यज्ञद्रुन्धे वावरुन्धे यद्रुन्धे रुन्धे यद्ब्रूयात् ब्रूयात् यद्रुन्धे रुन्धे यद्ब्रूयात् ब्रूयात् यज्ञद्ब्रूयात् विधे विधे ब्रूयात् यज्ञद्ब्रूयात् विधे ब्रूयात् ब्रूयात् विधे विधे ब्रूयात् विधे यज्ञस्थानं यज्ञस्थानमिति विधे विधे यज्ञस्थानमिति यज्ञस्थानमिति यज्ञस्थानमुच्छेद यज्ञस्थानमिति यज्ञस्थानमुच्छेद यज्ञस्थानमुच्छेद वृधातु वृधात्मुच्छेद यज्ञस्थानं यज्ञस्थानमुच्छेद वृधातु स्थानमिति यज्ञस्थानमुच्छेद वृधातु वृधात्मुच्छेद उच्छेद वृधात्मुच्छेद वृधात्मुच्छेद उच्छेद वृधात्मुच्छेद यज्ञस्थानमेव परिपर्येव यज्ञस्थानं यज्ञस्थानमेव परिपर्येव परिपर्येवैव परिवृणक्ति वृणक्ति पर्येवैव परिवृणक्ति प्रजापति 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 वृणक्ति वृणक्ति प्रजापति यज्ञं यज्ञं प्रजापति वृणक्ति वृणक्ति प्रजापति यज्ञं यज्ञं प्रजापति यज्ञमसृजता यज्ञमसृजता Chaduraya
यज्ञ
तस्यैतस्य यज्ञश्चिद्यते सिद्ध्यते सिद्ध्यते यज्ञो यज्ञसिद्ध्यते यो सिद्ध्यते यज्ञो यज्ञसिद्ध्यते यः सिद्ध्यते यो यश्चिद्यते सिद्ध्यते यो अग्निमग्नि यश्चिद्यते सिद्ध्यते यो अग्निं यो अग्निमग्नियो यो अग्निमुद्वासयते उद्वासयते यो यो अग्निमुद्वासयते अग्निमुद्वासयते अग्निमग्निमुद्वासयते बृहस्पतिमत्या बृहस्पतिमत्योद्वासयते अग्निमग्निमुद्वासयते बृहस्पतिमत्या बृहस्पतिमत्या बृहस्पतिमत्योद्वासयते उद्वासयते बृहस्पतिमत्यच्च बृहस्पतिमत्योद्वासयते उद्वासयते बृहस्पतिमत्यच्च ब्रह्म वै देवा